वेदवाणीं प्रवर्तये व्योम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहस्पतिर्वा मरुतः वृष्णिमातरः सुभञ्जावानो विदते भुजगमयः अग्निर्जिह्वा मनवः सूरचक्षसो विश्वेनो देवावसागमनिह भद्रं कर्णेभिः श्यामदेवा भद्रं पश्येमाक्षविरजतराः स्थिरैरङ्गे तृष्टो वाकुंसस्तनो बिभ्यसे महि देवहितं जदायो सतमेन्नु शरदो अन्ति देवा जत्रा न चक्रा जरसन्तनो नाम पुत्रासो तत्र पितरो भवन्ति मानो मध्यारे रेखतायुर्गन्तो सदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना जातमदित्रिजनितवामायि यथा समेहसे ततो नो भयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितुर्दुरितानि पराशुभा यद्भद्रं तन्नः शुभा शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः द्रवगुं शान्तिः शान्तिरेव तेषाम शान्तिरेधि ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु।